द्वादशस्कन्धः अथ सप्तमोऽध्यायः 7th chapter रागं वृन्दावनसारङ्ग। सूत उवाच अथर्ववित्सुमन्तुश्च शिष्यमध्यापयत्स्वकान् संहितां सोऽपिपत्याय वेददर्शाय च उक्तवान्। शौक्लायनर्ब्रह्मबलिः मोदोषपिप्पलायनिः वेददर्शस्य शिष्यास्ते पत्यशिष्यानतो शृणु। कुमुदः शुनको ब्रह्मन् जाजलिश्चाप्यथर्ववित् बभ्रुशिष्योधाङ्गिरसः सैन्दवायन एव च अधीयेतां संहिते द्वे सावर्ण्ये आध्यास्तथा परे नक्षत्रकल्पः शान्तिश्च कश्यपाङ्गिरसादयः एते अथर्वणाचार्याः शृणु पौराणिकान् मुने। त्रय्यारुणिः कश्यपश्च सावर्णिरकृतव्रणः वैशम्पायन आर्येतौ षड्वै पौराणिका इमे अधीयन्त शिष्यात् संहितामत्पितुर्मुखात् एकैकाम् अहमेतेषां शिष्यः सर्वाः समध्यगाम् कश्यपः अहं च सावर्णी रामशिष्यो कृतव्रणः अधीमहि व्यासशिष्यात् चतस्रः मूलसंहिताः पुराणलक्षणं ब्रह्मण्य ब्रह्मर्षिभिः निरूपितम् शृणुष्व बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गोऽस्यात् विसर्गश्च वृत्तिरक्षान्तराणि च वंशः वंशानुचरितम् संस्थाहेतुरपाश्रयः दशभिर्लक्षणैर्युक्तम् पुराणं तद्विदो विदुः केचित् पञ्चविधम् ब्रह्मण्य महदल्पव्यवस्थया अव्याकृतगुणक्षोभात् महतः त्रिविधोऽहमः भूतमात्र इन्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतान् आनेतेषां वासनामयः विसर्गोऽयं समाहारः बीजात् बीजं चराचरम् वृत्तिः भूतानि भूतानां चराणाम् अचराणि च कृतास्वेन नृणां तत्र कामाचोदनयापि वा रक्षाच्युतावतारेह विश्वस्यानुयुगे युगे तिर्यन्मर्त्य ऋषिर्देवेषु हन्यन्ते त्रयी द्विषः मन्वन्तरं मनुर्देवा मनुपुत्राः सुर ईश्वरः ऋषयः अंशावतारश्च हरेः षड्विधम् उच्यते राज्ञा ब्रह्म प्रसूतानां वंशः त्रैकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्रये नैमित्तिकः प्राकृतिकः नित्यम् आत्यन्तिको लयः संस्थिते कविभिः प्रोक्ता चतुर्धास्य स्वभावतः एतुर्जीवोऽस्य सर्गादेः अविद्या कर्मकारकः यं चानुशयिनं प्राहुः अव्याकृतमुता परे व्यतिरेकान्वयो यस्य जाग्रत् स्वप्न सुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः पदार्थेषु यथा द्रव्यम् सन्मात्रं रूपनामसु बीजादिपञ्चदान्तासु ह्यवस्थासु युतायुतं विरमेत यदा वित्तं हित्वा वृत्तित्रयं स्वयं योगेन वा ददात्मानं वेदेहाया निवर्तते एवं लक्षणलक्ष्यानि पुराणानि पुराविदः
मुनयः अष्टादश प्राहुः क्षुल्लकानि महान्ति च ब्राह्मं पाद्मं वैष्णवं च शैवं लैङ्गं सगारुडम् नारदीयं भागवतम् आग्नेयं स्कान्दसंहितम् भविष्यं ब्रह्मवैवर्तम् मार्कण्डेयं स वामनम् वाराहं मात्यं कौर्मं च ब्रह्माण्डाख्यम् इति त्रिषट् ब्रह्मण्यदं समाख्यातुं शाखा प्रणयनं मुनेः शिष्य शिष्य प्रशिष्यानां ब्रह्मतेजो विवर्धनम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे सप्तमोऽध्यायः। श्री अरगे नमः। श्री अरगे नमः। श्री अरगे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।